ಎರಡು ನಿಮಿಷಗಳ ಕಾಲ ಆ ದುರ್ಗೆ ನಮಸ್ಕಾರವನ್ನು ಮಾಡುವಂಥದ್ದು ದುರ್ಗಾ ನಮಸ್ಕಾರ ಅದರಿಂದ ನಮಸ್ಕಾರ ಮುದ್ರೆಯಲ್ಲಿ ನೇರವಾಗಿಕೊಂಡು ಆ ತಾಯಿಯನ್ನು ಧ್ಯಾನಿಸಿಕೊಳ್ಳುವುದು ದೇವ್ಯಾಹತೆ ತತ್ರ ಮಹಾಸುರೇಂದ್ರೇ ಸೇಂದ್ರಾಸುರಾವನ್ ನಿರೋಗಮಾತ್ನಾ

महीस्वरूपेण यतस्थितासि अपां स्वरूपस्वसितजातयेतत् आप्याजते दृथमलङ्घ्यवीर्ये तुं वैष्ठवीशक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तवदे विभेधाः त्रिजत्समस्तात् सकला जगत्सु त्वजैकया पूरितमम्बजैतत् का तेस्तु द्विष्टव्यपरापर्वतिः सर्वभूताय दादेव भुक्ति मुक्तिप्रदायिनिकये का भवन्तु परमोऽग्रयः सर्वस्य बुद्धिरूपेण जनचन्द्रिसंस्थिते स्वर्गापवर्गदे देवी दे नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतो शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सद्वार्थसाधिके शरण्ये लम्बके गौरे नारायणी नमोऽस्तुते सृष्टिस्थितिनिरोधाना षष्टिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनान्त परित्राणपरायणे सर्वस्यार्तिघरे देवि नारायणी नमोऽस्तु ते हंसयुक्तविमास्ते ब्रह्माणि रूपदारिणि कौशाम्बः क्षरिके देवि नारायणी नमोऽस्तु त्रिशूलचन्द्राहि धरे महावृषभवाहिनी माघेश्वरी स्वरूपेण ಾರಾಯಣೀ ನಮೋಸ್ತು ಮಯೂರಗೋಕುಟವ್ರತೆ ಮಹಾಷಷ್ಟಿ ದೇನೇ ಕೌಮರೀಪ ಸಂಸ್ಥೆ ನಾರಾಯಣಿ ನಮೋಸ್ತು ತೇ ಶಂಕಚಕ್ರಗದಾಶಾಂಗ ಗೃಹೀತ ಪರಮು ಪ್ರಶೀಲ ವೈಷ್ಣವೇ ನಾರಾಯಣೀ ನಮೋಸ್ತು ತ गृहीतोग्र महाचक्रे दंष्टोत्कृत वसुंधरे वराह रूपिणी शिवे नारायणी नमोस्तुते नृसिंह रूपेणोग्रेण हम तुम दैत्याण सहिते नारायणी नमोस्तुते किरीटिनि मघावज्रे सहस्रनयनोज्ज्वले रुद्रप्राणहरे जैन्द्रि नारायणी नमोऽस्तुदे शिवदूती स्वरूपेण हत दैत्यमहाफले घोररूपे महादावे नारायणी नमोऽस्तुदे तंश्राकरालवदने शिरो विभूषणे मुण्डे मुण्ड मदने नारायणी नमोऽस्तु ते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुटिस्त्वे धुवे मकाराद्रिमगामाये नारायणी नमोऽस्तु ते मेधे सरस्वति वरे भूतिभा प्रवितामसि निजते त्वं प्रसीदेषि नारायणे नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते व्यत्राहिनो देवी दुर्गे देवी नमोतुते ये तत्ते वदनम् सौम्यम् लोचनत्रयभूजितम् पातु नः सर्वभूतेभ्यः कात्यायनेन ज्वाला हशेषासुरसूदन त्रिशूल पात नो भीते भद्रकाी नमोस्तु ते शिनस्ति तैक्यते जायन्ति स्वनेना पूर्यया जगत सा खंडा देवी पापेभ्यो न सुता असुरा सुखवसा पंकजर्चित करो ज्वल शुभाय पण्डो भवय वय सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसादिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसादिके शरण्ये त्र्यम्बके गौरे नारायणी नमोस्तु ते नारायणी नमोस्तु ते